ओम क्षेत्रपालाय स्वाहा। ओम ग्रामदेवाय स्वाहा। खोइ खोइ मलाई अलिकति। ओम स्वर्गेन्द्राय स्वाहा। ओम पाताल वासुदेव्य स्वाहा। ओम मित्रलोकाय स्वाहा। ओम मान्धात्रे स्वाहा। ओम तीर्थराजाय स्वाहा। ओम व्रतराजाय स्वाहा। ओम पूर्णदीपालेभ्यो स्वाहा। ओम तिथिभ्यो स्वाहा। ओम नक्षत्रेभ्यो स्वाहा। ओम योगेभ्यो स्वाहा। ओम वारेभ्यो स्वाहा। ओम करणेभ्यो स्वाहा। ओम वातेभ्यो स्वाहा। ओम मेघेभ्यो स्वाहा। ओम समुद्रेभ्यो स्वाहा। ओम नदीभ्यो स्वाहा। इष्टदेवताभ्यो स्वाहा। कुल देवताभ्यो स्वाहा। घरका विघ्नवासिनी 12 वर्ष कुल देवता भनेर 8 खेप दिनु। विघ्नवासिनी घरका विघ्नवासिनी 12 वर्ष कुल देवता भनेर 8 खेप दिनु। ओम भैरवाय स्वाहा। अलिकति ओम पुग्छ नभए अक्षता। भाइले ओम भैरवाय।